ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 15 श्लोका 10। परम किमु बहूक्त्या, परम किमु बहूक्त्या त्वत्पद अम्भोज भक्तिं, त्वत्पद अम्भोज भक्तिं, त्वत्पदाम्भोज भक्तिं, त्वत्पदाम्भोज भक्तिं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं। सकलभयविनेत्रीं, सकलभयविनेत्रीं सर्वकाम उपनेत्रीं, सर्वकाम उपनेत्रीं, सर्वकामोपनेत्रीं, सर्वकामोपनेत्रीं। सकलभयविनेत्रीं सर्वकामोपनेत्रीं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं, वदसि खलु दृढं त्वं तत् विधूय आमयान् मे, तत् विधूय आमयान् मे, तत् विधूयामयान् मे, तत् विधूयामयान् मे। वदसि खलु दृढं त्वत् तद्विधूयामयान् मे, वदसि खलु दृढं त्वं तद्विधूयामयान् मे। गुरुपवनपुरेश, गुरुपवनपुरेश त्वयि उपाधस्त्व भक्तिं, त्वयि उपाधस्त्व भक्तिं। गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं, त्वय्युपाधस्त्व भक्तिं। गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। परम किमु बहूक्त्या त्वत्पादाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिं। परम किमु बहूक्त्या त्वत्पदाम्भोज भक्तिं, सकलभयविनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं तद्विधूयामयान् मे, गुरुपवनपुरेश त्वय्युपाधस्त्व भक्तिम्।